और ये दिवाकर जी आ गया था। नागता स्वामी जी, दिवाकर जी इंटरनेट प्रॉब्लम है, कनेक्टिविटी समस्या है। स्वामी जी अभी आ गए हैं, मैं भी हूँ, सब हैं यहाँ पर। नहीं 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 नहीं, अभी आए हैं, आ गए हैं, 5:10 पर आ गए हैं। अभी दिवाकर जी का कनेक्शन डिस्कनेक्ट हो गया। 5:18 पे तो अच्छा 5:20 पर आए होंगे अभी लग... अच्छा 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 महोदय किञ्चित् कालात् आगमिष्यन्ति। अच्छा तावत् अस्माभिः ये तथा च अपि च तिरोधानं न तथा च तत्तत्कालभव परिणतिविशेष विशिष्टेन अंजनेन क्रियमाणम् आवर्गविशेषकृतविशेषवत् अनित्यमेव तिरोभाव कर्म कर्मस्य तिरोभावस्य अपि कर्तृत्वं परमेश्वरस्यैव तस्मात् सत्यसंकल्पत्वादि तिरोधानस्यापि सत्यसंकल्पत्वादिभिः तस्य तिरोधानं भवति परमेश्वरस्य तिरोधानस्यापि परमेश्वरे कार्यत्वं युक्तम् कथं युक्तं यतोहि तत्तज्जाति प्रापक कर्म विशेषकृत अपहत पापमत्वादि आविर्भाव प्रयुक्त एव तस्मात् एतावता पतंजलि योग सूत्रेषु नानाविधानां संयमानां बहुप्रकारं यत् फलं प्रोक्तं तत् सत्यसंकल्पादि सिद्धिः अस्ति एतेषामेव सिद्धि इत्यादिवत् येषामपि संयमादि साध्यत्वं भवति यथा वर्षे प्रजादानं दूरे दर्शनं मनोजवता यच्चान्यद्देवं युक्तं ये आपस्तम्भ धर्मसूत्रादपि अत्र किञ्चित् उदाहृतं वर्तते ज्ञानप्रधानानाम् ऊर्ध्वरेतसाम् आश्रमाणां ज्ञानफलसत्यसंकल्पशालित्वमुत्कर्षम् आशङ्क्य स्यात्तु कर्मावयवेन तपसा वा स्यात् कश्चित् शरीरो अन्तवन्तं लोकं जयति सत्यसंकल्पसिद्धिश्च स्यात् न तु तज्ज्येष्ठ्याश्रमाणाम् इति ज्येष्ठ्याश्रमाणाम् एव तन्न भवति अन्याश्रमिणः अपि उपायान्तरैः सत्यसंकल्पत्वादि सिद्धयः प्राप्तुं शक्नुवन्ति तद् अस्माभिः उदाहृतम् आसीत् परिद्यो
संकल्प तदस्तु संपूर्णतम प्रसादात् सत्य संकल्प सिद्धिस्तु सदैव जायताम्। तत्र अवराश्रमिणाम् अपि संकल्प सिद्धि इत्यादीनां संभवः। तस्मात् सत्यसंकल्पत्वादि तिरोधानस्यापि परमेश्वर कार्यत्वं युक्तम्। किंच सर्वमेतत् तिरोधानं नमलाख्येन अंजनेन अनादिनापि सदैकरूपेण कृतम्। केवलम् अंजनं नाम आवरणं चक्षुरादि पिधान हेतु तत्र मलादि आवरणम् अत्र मन्ये ये आणव मायीय कार्मण मलानां विपेक्षया प्रोक्तं। मलाख्येन अंजनेन अनादिनापि सदैकरूपं तत् न कृतं, किन्तु नयनपटलवत् कालक्रमेण परिणतिं प्राप्नुवता। तथा च तत्तत्कालभव परिणति विशेष विशिष्टेनांजनेन क्रियमाणम् आवरग विशेषकृत विशेषवद अनित्यमेव। अंजनेन यत् कालभव परिणति विशेष विशिष्टेन अंजनेन यत् तिरोधानं क्रियते तिरोभावः तत् अनित्यमेव। अपि च तिरोधानं नांजनेनैव कृतम्। अंजनेन एव न कृतं तत् तत्र केवलम् अंजनेनैव न कृतम् इति पदसंगतिर्भविष्यति। किन्तु सर्गकाले अंजनेनैव भवति इति न निषिद्धम्। किन्तु सर्गकाले देहद्वयाकार परिणतया प्रलये सूक्ष्मावस्थां प्राप्तया मायया तत्तज्जात्यायुर्भोग प्रापक कर्मभिश्च कृतम्। चकारेण केवलम् अंजनेनैव मलं त्रिविधमलाख्येन अंजनेनैव तत् तिरोधानं न कृतं, किन्तु सर्गकाले देहद्वयाकार परिणता प्रलये सूक्ष्मावस्थां प्राप्ततया मायया तज्जात्यायुर्भोग प्रापक कर्मकाले कर्मभिश्च कृतम्। तत्र कर्माणि स्वरूपतः एव अनित्यानि। मायापि स्थूल सूक्ष्मावस्थिता अवस्था विशेषे विशेष वैशिष्ट्येन स्थूलावस्थायामपि तत्तद्देह विशेष वैशिष्ट्येन च अनित्येन तत्तदावरक विशेषानित्यत्वकृतं। तदा आहित विशेषस्य आवरणस्य अनित्यत्वम् अनिवार्यम् इति तस्य परमेश्वरे कार्यतायां न काचित् अनुपपत्तिः। तो एतावता तिरोधान तिरोभावकृत्यस्य परमेश्वर तत्र अनुग्रहादिवत् तिरोभावस्य अपि परमेश्वर कर्तृत्वम् एतावता साधितम्। अतएव तृतीये अध्याये पराभिध्यानात् तु तिरोहितं ततो हि अस्य बन्धविपर्ययात् इति विपर्ययौ इति सूत्रेण जीवस्य सत्यसंकल्पादेः संसारदशायां परमेश्वर संकल्पात् तिरोधाने प्रतिपादिते कथमनादिते अनादेः तिरोधानस्य परमेश्वराधीनत्वम् इत्याशंका निवृत्तये देहयोगाद् वा सोपीति तदनंतर सूत्रेण सर्गकाले तत्तद्देहाकार परिणत मायाकृतस्य प्रलयकाले सूक्ष्मावस्थमायाकृतस्य च तिरोधानस्य तिरोधायक विशेषकृत विशेषण नवनवत्वावश्यं भावो दर्शितः। केचित् मलिमस् अत्र तिरोधान हेतु परमेश्वर कृत्यम अंजनेन अंजनं तदनन्तरं अंजनं तदनन्तरं मायायापि तत्र कर्माणि तिरोधानम् एव। सर्गकाले देहद्वयाकार परिणतया प्रलये सूक्ष्मावस्थां प्राप्तया मायया अपि तज्जाति आयुर्भोग प्रापक कर्मभिश्च कृतं तिरोभावः। केचित्तु अत्र तिरोधायक विशेषकृत विशेषण नवनवत्वात् अवश्यं भावो दर्शितः। तिरोधान केचित्तु मलीमसेषु विषयेषु हेयत्वावरणं तिरोभाव इत्याहुः। अत्र तिरोभाव तिरोधान इत्यनयोः अत्र प्रपंचनिष्ठः वा और परमेश्वरनिष्ठः वा उभयः वा इति एतावता तिरोभावः मीमांसितम्।
यदपि तदपि वस्त्राच्छादित घटस्येव न विषयवर्गस्य तदाच्छादनकृतम् आवरणम् इति युज्यते। केषाञ्चित् मते विषयेषु यन्मालिन्यं भवति तेभ्यः यत् आवरणं भवति तेषां हेयत्वावरणं तस्य नाम तिरोभावः। तदपि वस्त्राच्छादित घटस्येव न विषयवर्गस्य तदाच्छादनकृतम् आवरणम् इति युज्यते। तो तदाच्छादनकृतम् आवरणं वस्त्रेण आच्छादित घटवत् विषयवर्गस्य तदाच्छादनकृतम् आवरणं न युज्यते। कश्चित् वस्त्रेण घटम् आच्छन्नं स्यात् तं दृष्ट्वा तत् घटस्य आवरणं भवति इन्द्रियादीनां तत्र आच्छादन तत् विषयवर्गस्य आच्छादनं न भवति। दृष्टावारक मलमाया कर्म व्यतिरेकेण दृश्यावारककल्पनायां प्रमाणाभावात्। दृष्टावारक दृष्टायाः आवारक आच्छादकं यत् मल माया कर्म तद्व्यतिरिक्तं दृश्य आवारक कल्पनायां कश्चित् प्रमाणं नास्ति शास्त्रान्तरेषु। किन्तु विषयगत हेयत्व प्रतीति अभाव निर्वाहकं दृष्टाच्छादनम् एव तथा व्यवहृतम् इति नार्थतो भेदः। विषयगत हेयत्व प्रतीत्याभाव निर्वाहकं यथा वस्त्राच्छन्नं घटं वस्त्राच्छन्न घटवत् वस्त्राच्छन्न घटादिवत् विषयगत हेयत्व प्रतीति अभाव निर्वाहकं दृष्टाच्छादनम् एव तथा व्यवहृतं तथा व्यवहृतं तिरोभावपदेन व्यवहृतम् इति अर्थतः भेदः नास्ति। अन्ये तु जीववर्गस्य अत्र केचित् तु मतान्तरम् उदाहृतम्। अन्ये तु अन्येषां केषाञ्चित् मते अन्ये तु जीववर्गस्य स्वस्वानुगुणभोगाद् अप्रच्युतिः तिरोभावः ततो अप्रच्यावनं स्वसंस्कारोचितात् भोगाद् अप्रच्यावः शरीरिणां प्रोक्तं संरक्षणं नाम न्यायेन परिपालनम् इत्यादि ग्रन्थेषु संरक्षणादि शब्देन प्रसिद्धं तिरोभावनम् इत्याहुः। अत्र तिरोभाव इति नाम जीववर्गस्य स्वानुगुणभोगाद् भोगात् अप्रच्युतिः। स्पष्टं भवति न वा? एकस्य तिरोभावः व्याख्यातम्, अपरेषां मते तिरोभावः भवति जीवानां जीववर्गस्य स्वानुगुणभोगाद् अप्रच्युतिः तिरोभावः ततो अप्रच्यावनं स्वसंस्कारोचितात् भोगाद् अप्रच्यावः शरीरिणां। ये अत्र प्रोक्तं स्वसंस्कारोचितात् भोगाद् अप्रच्यावः शरीरिणां प्रोक्तं संरक्षणं नाम न्यायेन परिपालनम् इत्यादि ग्रन्थेषु संरक्षणादिशब्देषु संरक्षण इति शब्देन अपि तिरोधानं सूचितम्। तिरोधानस्य अपरा व्याख्या भवति। एतस्मिन् पक्षे तिरोभावस्य अनित्यत्वं सूपपादमेव। तस्मिन् पक्षेपि यत् स्वानु अनुगुणभोगाद् प्रच्युतिः तत् चिराय न भवति। कदाचित् विषयेन्द्रियसन्निकर्षजन्य भोगेभ्यः संस्कार अनुरूप भोगेभ्यः संयोगः भवति, कदाचित् वियोगः भवति, अतएव तत्तिरोभावः चिराय न भवति। अर्थात् एतस्मिन् पक्षे तिरोभावस्य अनित्यत्वं सूपपादमेव। तिरोभाव शब्दस्य तस्मिन् अर्थे वृत्तिः परं दुरुपपादा। अंतर्धाने तिर्यगर्धे तिर इत्यव्ययं भवेत्। तिर इत्यव्ययः तिर्यगर्धे अंतर्धाने अव्ययः प्रयुज्यते नैघण्टुक प्रसिद्धार्थमध्ये। तत्र एकैव पर्यायत्वेन स्वीकृतं शिवार्गमणिदीपिकाकारेण। तिरोधानम् अपि तिरोभावः अपि सूत्रकारस्य तत्राभिप्रायस्तु दुरुपपादः। नैघण्टुक प्रसिद्धार्थमध्ये निघण्टु इत्यस्मिन् कस्यचित् अर्थस्य अग्रहणात् तस्मिन् अंतर्धाने तिर्यगर्धे तिर इत्यव्ययं भवेत्।
निघण्टु इत्यस्मिन् अपरे तु प्रलये चेतनाचेतनप्रपञ्चस्य सूक्ष्मावस्थापत्तिः तिरोभाव इत्याहुः। अपरे नाम अत्र केचन पाञ्चरात्रादयः अपि अत्र तिरोभाव इति नाम नास्ति, आवरणशक्तिः इति परमेश्वरस्य या मन्यते प्रभा आवरणविक्षेप विसृषु शक्तिषु आवरणशक्तिरेव अत्र तिरोभाव इति पदेन निर्दिष्टा। प्रलये चेतनाचेतनप्रपञ्चस्य सूक्ष्मावस्थापत्तिस्तिरोभाव इत्याहुः। तस्मिन् पक्षे तिरोभावस्य नित्यत्वं तिरोभावशब्दस्य प्रसिद्धार्थपरत्वं च सोपपादमेव। अस्मिन्नपि चेतनाचेतनप्रपञ्चस्य सूक्ष्मावस्थापत्तिः तिरोभाव यत् उक्तं तत्र तस्मिन् पक्षे अनित्यत्वं सुष्ठुतया तस्मिन् पक्षे उपपादनीयम्। तस्मिन् पक्षे तिरोभावशब्दस्य प्रसिद्धार्थपरत्वं सोपपादं, सूत्रकारस्य तत्राभिप्रायस्तु दुरुपपादः। सूत्रकारस्य अभिप्रायः तिरोभाव इत्यस्मिन् सूत्रकारस्य को अभिप्रायः जन्मस्थिति प्रलय तिरोभावः। जन्मस्थिति तिरोभाव अनुग्रह रूपं कृत्यम् अस्य चेतन सम्मेलन समरसीभूतस्य प्रपंच विलासस्य यतु तो ये तिरोभाव अनुग्रह रूपं कृत्यं कस्य यस्मात् तद्ब्रह्म चेतन सम्मेलन समरसीभूतस्य प्रपंच विलासस्य यतः तो अस्य तिरोधान इति यस्य प्रपंचनिष्ठत्वम् एव तावत् सूत्रकारमतं भवति इति अप्पय्यदीक्षितः। सूत्रकारस्य तत्राभिप्रायः दुरुपपादः। तत्र निगूढोऽभिप्रायः सूत्रकारेण स्पष्टतया न प्रतिपादितं। प्रपञ्चनिष्ठः वा ब्रह्मनिष्ठः वा परमेश्वरनिष्ठः वा इत्यादि शब्देन अतएव भाष्यान्तर्गृहीत जन्मस्थिति भंग व्यतिरेकेण तिरोभावानुग्रहाः अप्यत्र भाष्ये गृहीतौ। सूत्रकारस्य न तु भाष्यकारस्य तो प्रमादः जातः। सूत्रकारस्य तत्राभिप्रायस्तु दुरुपपादः। अत्र केवलं जन्माद्यस्य यतः इति यास्कपठितं जन्म उत्पत्ति स्थिति यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इत्यादि त्रिसॄणां यत्र कृत्यानां कृत्यं त्रीणि एव सन्ति कृत्यानि, किन्तु अत्र भाष्ये भाष्यान्तर्गृहीत जन्मस्थितिभंग व्यतिरिक्तेन भाष्यान्तरं शाङ्करभाष्यादौ अत्र के शाङ्कराद्वैतिनः अत्र प्रत्यवस्थिताः यास्कपठितानि त्रीणि एव कृत्यानि भवन्ति। पञ्चकृत्यः परमेश्वरः इति आगमिकानां प्रतिज्ञा वर्तते। वैदिकानां पक्षे तु त्रीणि एव कृत्यानि। अत्र भाष्यान्तरमन्ये भगवत्पादभाष्यम् अभिप्रेतम्। भाष्यान्तर्गृहीत जन्मस्थितिभङ्गव्यतिरेकेण तिरोभावानुग्रहाः अपि अत्र भाष्ये गृहीतौ। तत्र हेतुः पराविधानात् तु तिरोहितं ततो यस्य बन्धविपर्ययौ इति सूत्रे तिरोभावस्य तन्मूलबन्धसहितस्य बन्धविपर्ययरूपमोक्षस्य च परमेश्वरसङ्कल्पाधीनत्वेन व्यवहारदर्शनात्। अत्र तिरोभावः अत्र किं पराविधानात् तु तिरोहितं ततो यस्य बन्धविपर्ययौ। सूत्रे तिरोभावस्य तन्मूलबन्धसहितस्य बन्धविपर्ययरूप बन्धस्य विपर्ययः मोक्षः। अत्र द्विवचनात् बन्धश्च और मोक्षश्च इति सिद्ध्यति। कथम् अग्रे पठ्यताम् तिरोभाव
बंध विपर्यय रूप मोक्षस्य च परमेश्वर संकल्पाधीनत्वं अधीनत्वेन व्यवहार दर्शनात् मूल सूत्रे तु पराविधानात् तिरोहितं ततो हि यस्य बंध विपर्ययौ बंध विपर्ययौ अत्र बंधस्य विपर्ययश्च द्विवचनेन बंध विपर्ययरूप मोक्षस्य अनेन पय्यदीक्षितेन एकवचनं गृहीत बंधस्य विपर्ययः मोक्षः बंध विपर्यय रूप मोक्षस्य च परमेश्वर संकल्पाधीनत्वेन व्यवहार दर्शनात् न च तत्र तिरोभावः प्रलय काल भव सूक्ष्मावस्था आपत्तिरूपः आपत्तिरूपः पुरा तिरोभाव इति पदस्य मतान्तरेण भिन्न मतवद्भिः भिन्न मतावलम्बिभिः यादृशं तिरोभावपदं व्याख्यानं तम् एकैकं कृत्वा अत्र निरसति। तिरोभावः प्रलयकालभव सूक्ष्मावस्थापत्तिरूपः अत्र तिरोभावः न भवति। किन्तु आजान सिद्ध संख्य संकल्पत्वादि आवरण रूप एव तिरोभाव स्वभावस्य आवारकत्वम् ईदृशस्य स्वभावस्य आजान सिद्ध आजान लोका किं भवन्ति यदि आजान देवाः केचन भवन्ति आजान देवा आजान सिद्ध सत्य संकल्पत्वादि नाम यत् आवरणं भवति आच्छादनं भवति तस्य नाम तिरोभावः। अयं दोषः पूर्वयोरपि पक्षयोः तुल्यः तस्मात् सूत्रकार विवक्षितस्य तिरोभावस्य अनित्यत्वेन परमेश्वर अधीनत्वं प्रागुक्त प्रकारणैव उपपादनीयम् तिरोभावस्य अनित्यत्वेन तिरोभावः एकस्तु अनित्यम् इति साधितं द्वितीयं परमेश्वराधीनत्वम् इति साधितं तत्र पूर्वोक्तप्रकारेणैव उपपादनीयं पूर्वोक्तेषां सर्वादौ यत् प्रोक्तं केचित् मलिमसेषु विषयेषु तानपि निरस्य अन्ये तु जीववर्गस्य एतान् अपि विहाय पुरा यत् तिरोभावस्य एकस्तु अनित्यत्वं द्वितीयः परमेश्वर अधीनत्वम् एव यद् आजान सिद्ध सत्य संकल्पत्वादि आवरण रूप तिरोधाने व्ययमेव दोषः समायातः ननु स्थितिः कथं परमेश्वर कार्येषु परिगण्यते सृष्टं यावन्न संहरति तावत् तस्य स्थितेः स्वतः एव सिद्धे यदि संहार पूर्ववर्ती यावत् स्थितिः परमेश्वर कार्येषु कथं परिगण्यते तत्र तु स्थितिः नाम कस्यच यथा भाष्येऽपि अस्माकं मते वर्तते स भगवान् सृष्टो इदं जगत् तस्य स्थितिं चिकीर्षु असौ कथयति स्थितिः नैव भवति स्थितिः स्वयमेव भवति यावत् संहारः न भवति तावत् स्थितिरेव भवति परमेश्वरस्य जगतः सृष्टेरनन्तरं स्थितेः स्थितिचिकीर्षा स्थितिकृत्यं कथम् अत्र स्वतैव सिद्धे यदि संगरतान्यः प्रसक्तः स्यात् तदा संहारे प्रवृत्तस्य तस्य निवारणं कार्यम् इति राज्यस्थितौ राजैव प्रपञ्चस्थितौ ईश्वरस्य अपेक्षा स्यात्। तेषां मते पूर्वपक्षिणां मते स्थितिकृत्यम् एव न भवति परमेश्वरः स्थितिः स्वयमेव भवति यावत् संहारः न भवति तावत् स्थितम् एव तावत् परमेश्वरः स्वयं यावत् न सञ्जीर्षति एव स्थिति तर्हि एव भवति भविष्यति यदि संहारकर्ता कश्चित् सृष्टिकर्तुः स्थितिकर्तुः भिन्नः कश्चित् स्यात् संहारकः परमेश्वरः प्रपञ्चस्य उपादानम् अपि इति प्रपञ्चस्थितौ तदपेक्षा केन वार्यते तत् कथं भवति तो अत्र सत्यं
सत्यम विवादिना एतावता आशंकितं स्थितिकृत्यमेव न भवति और स्यात् चेत् यदि संहारकर्ता कश्चित् अन्यः पुरुषः स्यात् संहारकर्ता तर्हि एव तस्य प्रतियोगित्वेन स्थितिकृत्यं परमेश्वरस्य वरं स्यात्। को आसीत् परमेश्वर प्रपंच सत्यं सत्यं स्थितौ कुलालादिकर्तृभावेऽपि वृदादि उपादानमस्त्येव। परमेश्वरः प्रपंचस्य उपादानमपि इति प्रपंचस्थितौ तदपेक्षा केन वा वार्यते तत्संकल्पापेक्षापि उपपादयामः। समानकालजन्मनोः अल्पाधिकालावस्थायित्वलक्षणमस्ति स्थितिवैषम्यं। तदिदं स्थितिहेतु अदृष्टवैषम्यकृतं वाच्यं। तत्र चेतनयोः स्थितिवैषम्यं स्वस्वादृष्टवैषम्यकृतम्। अचेतनयोस्तु तद्भोक्तृदृष्टवैषम्यकृतमिति विशेषः। दृष्टवैषम्यं वैषम्यं कति विधः भवति? तत् संकल्पापेक्षाम् अप्युपपादयामः समानकालजन्मनोः अल्पाधिककालावस्थायित्वलक्षणम् अस्ति स्थितिवैषम्यं। तत् स्थितिवैषम्यं किं भवति? समानकालजन्मनोः अल्पाधिककालावस्थायित्वलक्षणं भवति स्थितिवैषम्यं। प्रश्नं स्थितिवैषम्यं किम्? तदिदं स्थितिहेतु अदृष्टवैषम्यकृतं वाच्यं। ये वैषम्यं कुतस्मात् आगतः? स्थितिहेतु अदृष्टवैषम्यं द्वितीय। तत्र चैतन्योः स्थितिवैषम्यं स्वस्व अदृष्टवैषम्यकृतं। स्पष्टं जातम्? स्थितिवैषम्यं चैतन्योः स्थितिवैषम्यं स्वस्व अदृष्टवैषम्यकृतं भवति। चैतन्योः यत् स्थितिवैषम्यं भवति दृष्टवैषम्यं अदृष्टवैषम्यं तत् अदृष्टवैषम्यं कृतं भवति। अचेतनयोस्तु तद्भोक्तृदृष्टवैषम्यकृतम् इति विशेषः। अचेतनयो या स्थितिर्भवति, अचेतनयोः यत् स्थितिवैषम्यं भवति तद् भोक्तृदृष्टवैषम्यकृतम् इति विशेषः। चैतन्यपक्षे स्व अदृष्टवैषम्यकृतम्, अचेतनजडे तद् भोक्तृदृष्टवैषम्यकृतम्। तद् अदृष्टद्वयं तज्जन्यकार्यगत अल्पाधिककालावस्थानाविसन्धिमत् परमेश्वरप्रेरणाधीनकर्मानुष्ठानप्रभवम् इति सिद्धैव। तद् अदृष्टद्वयम्, अदृष्टवैषम्यं भोक्तृ अदृष्टवैषम्यं स्व अदृष्टवैषम्यं विप्रकार अदृष्टवैषम्यम् अदृष्टद्वयं तज्जन्य कार्यगत अल्पाधिककालावस्थानाभि अभिसन्धिमत्। तत्र एकेन अल्पकालस्थायित्वं भवति, अन्येन अधिककालस्थायित्वं भवति इत्येव स्थितिवैषम्यम्। अभिसन्धिमत् तदभिसन्धिमत् परमेश्वरप्रेरणाधीन परमेश्वरेण प्रेरित कर्मानुष्ठानवशात् कर्मानुष्ठानस्य फलभूतम् इदं विप्रकारम् अदृष्ट वैषम्यं, स्वस्वादृष्टवैषम्यं और भोक्तृदृष्टवैषम्यं, विप्रकारं वैषम्यं परमेश्वरस्य प्रेरणाधीन कर्मानुष्ठान प्रभवम् तद्सिद्धैव तयोरल्पाधिककालावस्थितेः परमेश्वर संकल्पापेक्षा। तत्र अल्पाधिककालावस्थितिः अपि परमेश्वर संकल्पवशात् एव भवति। किंच जन्मवतः प्रपञ्चस्य यावन्नाशम् ये वादिनः यथाशङ्कितं स्थितिकृत्यम् एव नास्ति, स्थितिकृत्यं यावत् प्रलयः न भवति तावत् स्थितिः स्वरसिता भवति एव। अतएव स्थितिः नाम द्वितीयं कृत्यं न अपेक्षते, निरर्थकं।
तस्य उपोद्बलकत्वेन अत्र युक्तयः दीयन्ते। स च व्यापारो जन्मवद्दिनं यावन्नाशं वित्तं तिष्ठतु इत्याज्ञारूपः तस्य संकल्प एव। परमेश्वरस्य कीदृशः संकल्पापेक्षा यावत् प्रपञ्चस्य नाशं स्थितिः ऊह्यमानजलकुम्भस्य स्थितिः देवदत्तस्यैव परमेश्वरस्य धारणव्यापारे जलकुम्भं देवदत्तः यावत् जलकुम्भं वहति तावत् स्थितिः तदनन्तरं तस्य घटस्य नाशः मधुकरनिपातघटनाशादिवत् स च प्रकार व्यापारो जन्मदितं यावन्नाशं वित्तं तिष्ठतु इत्याज्ञारूपः तस्य संकल्पः तस्य परमेश्वरस्य व्यापारः यत्पुरा यत्कृतं परमेश्वरसंकल्पः तत् कीदृशः व्यापारः यावत् नाशं इत्थं तिष्ठतु इत्याज्ञारूपः तस्य परमेश्वरस्य संकल्पः। अत्र श्रुतिः प्रस्तूयते तस्यैवाक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः यावा प्रसिद्ध्यो विद्यते तिष्ठतः इत्यादि श्रुतेः। बृहदारण्यके स्वाध्याय कदाचित् अभूत् न वा? बृहदारण्यकम् अक्षरं परान्तर्धृतेः सा च प्रशासनादिति सूत्रयोः तथैव प्रतिपादयिष्यमाणत्वात् च अक्षराम्बरान्तर्धृतेः और सा च प्रशासनादिति उभयोः अस्मिन् स्थितिकृत्यस्य एव किं प्रतिपादकत्वं भवति। केचित्तु प्रपञ्चान्तर्गत चेतनाचेतन पदार्थानां परमेश्वर नियुक्तस्य स्वकार्यकारणे मर्यादायाम् अवस्थितिः स्थितिः इत्याहुः। साप्यत्र स्थितिशब्देन संग्राह्यैव। एतस्यैवाक्षरस्य प्रशासने गार्गिप्राच्योन्या नद्यः स्यन्दन्ते श्वेतेभ्यः पर्वतेभ्यः प्रतीच्योन्याः यां यां च समन्वेति। एतस्य वा अक्षरस्य प्रशासने गार्ग्यदत्तो मनुष्याः प्रहसन्ति यजमानं देवाः दर्वीन् अन्वायत्ताः इति ईशान् तस्मात् वातः भवते देशोदेति सूर्य इत्यादि स्तुतिः। कूर्मपुराण वायु संहितादिगत नियोगाध्याय वचन वृंदाच्च परात्तु तच्छ्रुतेः अंतर्याम्यादि दैवादिषु विद्यतेकरणयोः चेतना व्यापारस्य परमेश्वर प्रेरणाधीनत्वस्य व्यवस्थापयिष्यमाणत्वाच्च। तस्मात् सौत्रेण जन्मादि शब्देन परमेश्वर कर्तृकं जन्मादि प्रपंच धर्म पंचकं ग्राह्यमिति युक्तमेव। एकवचनं जन्मादीनां समुदायोपलक्षणं न द्वेकैकमिति ज्ञापनार्थम्। यद्यप्येकैकमपि लक्षणं भवितुमर्हति अनतिप्रसंगात् अत्र तस्य प्रसंगः नास्ति। एकैकमपि लक्षणं भवितुम् अर्हति। एकवचनं जन्माद्यस्य यतः इत्यस्मिन् जन्म एकः, स्थितिः एकः, संहारः एकः। तच्च एकवचनं यद्वा स्थितिशब्देन मर्यादायां परमेश्वर नियुक्त स्वस्वकार्यकरणे स्वकार्यकरणे मर्यादायाम् अवस्थितिः। मर्यादायाम् अवस्थितिरेव स्थितिः। स भगवान् सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः धर्मं ग्राहयामास वेदोक्तम्। सृष्ट्वेदं जगत् तस्य स्थितिं चिकीर्षुः धर्मं ग्राहयामास वेदोक्तम्। तत्र स्थितिः मर्यादाम् अवस्थितिः अपि केचित् स्थितिः इति कथयन्ति।
मर्यादायाम् अवस्थानम् एव स्थितिः सापि अत्र स्थितिशब्देन संग्राह्य एव तस्यापि अत्र शिवार्कमणिदीपिका दीपिकाकारः तस्य बाधं न करोति। एतस्यैव अक्षरस्य प्रशासने अस्यैव उपोद्बलकत्वेन अग्रे तस्य स्थितिं चिकीर्षुः मरीच्यादीन् सृष्ट्वाग्रे प्रजापतीन् धर्मं ग्राहयामास वेदोक्तं। धर्म नाम मर्यादायाम् अवस्थापयितुं परमेश्वर नियुक्त स्वस्वकार्यकरणे मर्यादायाम् अवस्थितिः। परमेश्वर नियुक्त अस्मिन् भवतां पाठः किं वर्तते? केचित् इत्यस्मात् अग्रे पठ्यताम्। परमेश्वर नियुक्त अच्छा पाण्डुलिपि नास्ति वदाम वर्तते जन्मादि तस्मात् सौत्रेण एकवचनं केचित्तु प्रपंचांतर्गत चेतना चेतन पदार्थानां परमेश्वर नियुक्त स्वस्वकार्यगणने मर्यादायाम् अवस्थितिः स्थितिरित्याहुः। ये केचित्तु नाम तेस्मदादयः एतस्यैव अक्षरस्य प्रशासने गार्गी इत्यादिभ्यः अस्यैव मर्यादायां स्थापनम् एव स्थितिः इति यायां च दिशमन्वेति। एतस्य वाक्यस्य प्रशासने गार्गी दलितो मनुष्यः सौत्रेण जन्मादि शब्देन परमेश्वर कर्तृकं जन्मादि प्रपंच धर्म जन्मादि प्रपंच धर्म पंचकम् जन्मादि धर्म पंचकं नाम अस्मिन् तिरोभाव अनुग्रहयोरपि समावेशः। एकवचनं जन्मादीनां तु समुदायोपलक्षणं न तु एकैकम् इति ज्ञापनार्थम् अनतिप्रसंगात्। यद्यपि एकैकम् अस्ति लक्षणम् एकैकम् अपि लक्षणं भवितुम् अर्हति। यद्यपि व्याकरणदृष्ट्या एकैकम् अपि लक्षणं समीचीनं तथापि अनतिप्रसंगात् अतिप्रसंगः अत्र नास्ति। सूत्रे एकैकमपि लक्षणं वरं स्यात् तत्र अतिप्रसंगदोषः न भविष्यति। जगदवाचित्वादित्यधिकरणे च श्रुतजन्ममात्र अक्षरम् अम्बरान्तर्धृतेः धृतेरिति अधिकरणे स्थितिकारणत्वमात्रस्य अत्ताचराचरग्रहणादित्यै अधिकरणे प्रलयकारणत्वमात्रस्य मोक्षोपदेशादिति सूत्रे मोक्षकारणत्वमात्रस्य तन्निष्ठस्य मोक्षो ये सर्वेपि अक्षराम्बरान्तर्धृते अनेन स्थितिकृत्यम् अधिकरणे स्थितिकारणत्वम् अस्य मात्रस्य अत्ताचराचरग्रहणात् इत्यनेन संहारकारित्वं प्रलयकारणत्वमात्रं तन्निष्ठस्य मोक्षोपदेशात् इति अनेन मोक्षकारणत्वम् अर्थात् अनुग्रहकारणत्वं तथापि जन्मादीनाम् अन्यतमकारणत्वस्य लक्षणतयोक्तौ तदितरकारण वस्तु अंतरसत्त्वशक्तया लक्षणीयस्य ब्रह्मणो निर्तिशयं बृहत्वं न सिद्ध्येत्। अधस्तत्ब्रह्मेति शेषाध्याहार लब्धलक्ष्य परब्रह्म शब्द समर्पित निरतिशय बृहत्व रूप लक्ष्याकार विपरीत बृहत्वशंकाद्यवच्छेदेन सप्रयोजनं समुदायस्य लक्षणीकरणम्। एवं जन्मादिसमुदायस्य लक्षणत्वम् अभिप्रेत्यैव यतो वेत्यादि लक्षणवाक्ये तद्ब्रह्मेति सकृत् लक्षण निर्देशः कृतः। लक्ष्य निर्देशः तद्ब्रह्म इति यतो वा येन जातानि यत् प्रयन् अभिसंविशन्ति इत्यादि यं प्रयन्ति अभिसंविशन्ति किं वर्तते सम्पूर्णं मंत्रः यं प्रयन्ति अभिसंविशन्ति इति यं प्रयन् क्षत्रि यं प्रयन् वर्तते यत् प्रयन्ति अभिसंविशन्ति
पर्यन्तविसंविशन्ति इति अंशन्ति तत्र एक सकृतलक्षणनिर्देशः तद्ब्रह्म ओ यम यम इति एक एव वर्तते तद्ब्रह्म इति सकृतलक्षणनिर्देशः कृतः तत्प्रदर्शितं कारणत्वं ब्रह्मलक्षणं सिद्धं कृत्वा तेन प्रसिद्धसृज्य भाव इन्द्रादिव्यावृत्या मंत्रार्थवादादि प्रसिद्धं महिम सकलदेवता मध्ये किं देवतारूपं ब्रह्म इति संशय निवृत्तावपि श्रुत्यंतर श्रुत जगत्कारण भाव हरिहरादि मध्ये किं देवतारूपम् इति संशयः निवृत्तेः तथा संशयानां ब्रह्मास्तित्वमात्रं जानतां केषाञ्चित् विमर्शप्रदर्शके ब्रह्मवादिनो वदन्ति इत्युपक्रम्य प्रवृत्तेः श्वेताश्वतरश्रुतिः वर्तते किं कारणं हरिः ओं ब्रह्मवादिनो वदन्ति किं कारणं ब्रह्म कुतो स्म जाता के जीवामकेन क्वच सम्प्रतिष्ठा अधिष्ठिता केन सुखेतरेषु वर्तामहे ब्रह्मविदो व्यवस्था इति मन्त्रे किं कारणं ब्रह्म इति विमर्शवाक्येन सामान्यतः प्रदर्शितं कारणत्वं तत्प्रपञ्चनपरैः पञ्चभिर्वाक्यैः पंचकृत्यकारितारूपत्वेन विवृतम् ये पंचकृत्यकारिता पंचभिर्वाक्यैः किं कारणं ब्रह्म एकः कुतो स्म जातः द्वितीयः जीवामकेम केन तृतीयः क्वच सम्प्रतिष्ठा चतुर्थः जीवामकेन क्वच सम्प्रतिष्ठा अग्रे किमस्ति अधिष्ठिताः केन सुखेतरेषु अधिष्ठिता केन सुखेतरेषु वर्तामहे इति पंचमः एवं पंचकृत्यकारितारूपत्वेन विवृतम् तत्र हि कुतस्म जाता इत्यादिभिः त्रिभिर्वाक्ये जन्मस्थितिप्रलयकारित्वम् उच्यते इति स्पष्टमेव येनाधिष्ठिताः सुखेतरेषु वर्तामः इति वाक्येन बन्धकारित्वम् उक्तम् सुखेतरेषु इत्यस्य द्वन्द्वसमासत्वे समासेन सुखदुःखात्मकेषु इत्यर्थः परदया पंचमी पुरुषेण वैषयिक सुखस्यापि दुःखपक्षे निक्षेपात् केवल दुःख रूप रूपेषु इत्यर्थपरतया तथा वा तथा भूतेषु जन्मप्रवाहेषु इत्यर्थवसानं ब्रह्मविदो व्यवस्था इत्यनेन केनेति पदानुष्ठङ्गवता बन्धनिवृत्तिकारित्वम् उच्यते ब्रह्मविदः ब्रह्मस्वरूपनिर्धारणपूर्वक तत्साक्षात्कारवतः पुरुषस्य व्यवस्था सकल दुःख वर्तामहे केन सुखेतरेषु अधिष्ठिता केन सुखेतरेषु वर्तामहे इत्यस्मिन् किं कृत्यं व्यवस्था सकल दुःख निवृत्ति पूर्वक निर्दिशयानंद प्राप्ति लक्षण विशिष्टावस्थस्य केवलं सुखमेव न तो कदाचित् अपि दुःखम् इति व्यवस्था वा ब्रह्मज्ञान फलात् कर्मफलादिव कदाचिदपि प्रच्युतिर्नास्ति एवं भूता मर्यादा ब्रह्मज्ञानस्य यत् फलं भवति तत् तत्संस्थो अमृतत्वमेति इत्यादिवत् तत्र कर्मफलादिवत् तद्यथे कर्मचितो लोकक्षीयते तथैवामुत्र इत्यादिवत् तत्र प्रच्युतिर्नास्ति इत्येवं भूता मर्यादा वा केन कारणभूतेन पुनर्दाहुर्येण कृता इति तदर्थः। अतः अत्र वादिना शंका क्रियते ननु लक्षणं लक्ष्यस्य इतरभेदसाधने शब्दविशेष्य वाच्यत्वसाधने वा हेतुतया उपयुज्यते। लक्षणं लक्ष्यस्य इतरभेदसाधने शब्दविशेषवाच्यत्वसाधने वा हेतुतया उपयुज्यते। हेतौ च व्यभिचारवारकमेव विशेषं निवेश्यं नान्यदिति नैयायिकानां मते एवं विधः पंचकृत्यकारित्वं न सिद्ध्यति येभ्यः लक्षणेभ्यः लक्षावच्छेदकं मन्तरेण लक्षणाया अनुभवतेः। अर्धघटिका वर्तते दिवाकरे किञ्चित् श्राव्यतां किञ्चित्
मालिनी विजयवार्तिकम् अस्ति न वा? मालिनी विजयवार्तिकं किञ्चित् अध्येष्यामः। तदनन्तरं मालिनी ननु ज्ञानकृतो मातृभावो विज्ञानमस्ति। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्त्यश्च चतुष्कसश्नवकं वीरावली पञ्चकं श्रीमन्मालिनी मन्त्रराजसहितं वन्दे गुरुमण्डलम्। ननु ज्ञानकृतो मातृभावो विज्ञानम् आत्मनि विज्ञातम् आत्मनि समवैति तो अन्यस्य कथं मातृत्वशङ्कनम्। पुराणेन संविद एव प्रमात्र प्रमेय इति त्रिधा भावं बिभर्ति तावता साधितम्। एक एव संविदः एकत्वम् अद्वितीयत्वम् एतावता साधितम्। वादिना शंक्यते ननु ज्ञानकृतो मातृभावो विज्ञानम् आत्मनि समवैति ततोऽन्यस्य कथं मातृत्वशङ्कनम्। विज्ञानं मातृभावः विज्ञानं ज्ञानेन यत् मातृभावः विज्ञातम् इति यत् जानाति जनाः ततो अन्यस्य आत्मनः अन्यस्य मातृत्वशङ्का कथं भवति। एतदेव वयं ब्रूमो ज्ञानं तत्रैव वैकुतः भयात् स्वपक्षपातान्ध तदैव उत्तरमप्यदात्। एतदेव वयं ब्रूमो ज्ञानं तत्रैव वैकुतः ज्ञानं तत्रैव तस्मात् आगतः भयात् स्वपक्षपातान्ध स्वपक्षपातभयात् तदैव उत्तरमप्यदात्। तो ये यत् अस्माभिः यत् पूर्वमेव प्रतिज्ञातं तदेव भवता प्रत्युत्तरितम्। यथेन्द्रियात्मसंयोगे मनः कारणमुच्यते तहि आत्मनोयोगे कारणान्तरमुच्यते। इंद्रिय आत्मसंयोगे यथा मनः कारणमुच्यते तथैव आत्ममनोयोगे कारणान्तरमुच्यतां। तथात्वे च अनवस्थैव मूलक्षतिकरी च तथा मूलक्षतिकरी च सा अथ स्वान्तात्मसंयोगो ध्रुव एवाभ्युपेयते। यदि इंद्रियात्मसंयोगस्य कारणं मनः तथैव आत्मनः मनसश्च संयोगे कश्चित् कारणान्तरं भवितव्यं। यदि कश्चित् कारणान्तरं तेन अनवस्था भविष्यति अनवस्थाया सति मूलविद्याया क्षतिर्भवति। अतः स्वान्त आत्मसंयोगे ध्रुव इवाभ्युपेयते। ज्ञातारस्यु यदा सुप्त मत्तमूर्छित दुर्भगाः न चैतत् भवतां ज्ञानमभीष्टं शाक्यशिष्यवत्। तस्मात् प्रत्यक्षता नाम कथम इंद्रियगोचरात् अथ प्रत्येकमेतेषां परीक्षायं प्रदीयते। तत्र अनवस्था व्यावर्धनाय अथ स्वान्तात्मसंयोगो ध्रुव एवाभ्युपेयते। अनेन किं यदि अनवस्था व्यावर्तनाय किं प्राप्यते यत् आत्मनः अन्तः येषां संयोगः नित्यम् एव भवति। ज्ञातारस्यु यदा सुप्तं मत्तदूर्चितदुर्भवः चेतद् भवतां ज्ञानम् अभीष्टं शाक्यशिष्यवत्। शाक्यशिष्य अस्माकम् अपि मुग्धमूर्छा इत्यादि अर्धसम्पत्तिः वर्तते। तत्र ज्ञातारस्युः तत्र ज्ञातारः सुप्त यथा सुप्तावस्थायाम् उन्मत्तः मूर्छिताः कस्मिन् दुर्गतिं प्राप्तः न चेतत् भवतां ज्ञानम् अभीष्टं शाक्यशिष्यवत् बौद्धादिवत् भवताम् एतद् ज्ञानम् अभीष्टं नास्ति। तस्मात् प्रत्यक्षता नाम कथम इंद्रियगोचरात् अथ प्रत्येकमेतेषां परीक्षेयते। इंद्रियगोचरात् पृथक् तस्मात् प्रत्यक्षता नाम कथम इंद्रियगोचरात् अतः इंद्रियगोचरात् प्रत्यक्षता नाम
भिन्नं कथं भवति, अतः अथ प्रत्येकमेतेषां प्रत्यक्षादीनाम् इन्द्रियाणां वा परीक्षा प्रदन्यते। तत्राणु नित्यं सर्वार्थं विवेकवल्लब्धभौतिकं मनस्तच्चापि नैवेह युक्तिसिद्धत्वमश्नुते। मातृता श्री राम। इंटरनेट का प्रॉब्लम है। हाँ हाँ, इंटरनेट का प्रॉब्लम है। ठीक है, थोड़ा सा मुझे भी श्री राम। क्या हुआ? अच्छा, जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट्। हे राम। अभौतिककृतं सर्वम् അവരോട് ഇത് പേടിത്ത് ये नेट् इत्यस्य बाधः आगतः। इदानीं मम ध्वनिः आयाति? आयाति स्वामीजन।
इदानीं बौद्धमतं निरस्तं तदनन्तरं ई काणादानां परमाणुवादिनां मतं परीक्षते। तत्राणु नित्यं सर्वार्थ वेगवल्लब्धभौतिकं लघु अभौतिकं मनस्तच्चापि नैव युक्तसिद्धत्वमश्नुते। तत्र अणुः नित्यं सर्वार्थवेगवत् लघु अभौतिकं मनस्तच्चापि नैवेह युक्तसिद्धत्वमश्नुते। अर्थात वैशेषिकानां मते अणुः नित्य सर्वार्थं वेगवत् इत्यादि मनः यथा परिभाषिते तद् मनः तादृशः न सिद्ध्यति युक्त्या। यदि मनः अणुः मनुश्चेत् शीघ्रसञ्चारी मनो यद् विषयान् मुहुः स्पृशेत् तदेव देहस्य भवेत् शवशरीरता। यदि शीघ्रसञ्चारी मनुः क्षिप्रवेगः और विषयान् बारंबारं स्पृशेत् तदेव देहस्य शववत् शरीरत्वं भवति। यदि मनः गत्वा विषयेन्द्रिय सन्निकर्ष समकालिकम् एव देहात् प्रच्युतः स्यात् शरीरे शववत् स्यात्। देहस्थोऽपि मनो योगे तथैव ज्ञानयोगतः एकाणुमात्रं जीवः स्यात् शिष्टं स्यात् घटकुण्डवत्। देहस्थेऽपि मनोयोगे तत्रैव ज्ञानस्य योगेन जीवः अणुमात्रं स्यात् और जीव व्यतिरिक्तं सर्वं घटकुड्ड जडं स्यात्। घट भित्ति इत्यादिवत् अन्यत् जीव व्यतिरिक्तानां जडत्वं स्यात्। तस्वान्तेन योगश्चेत् जातः क्वाप्यात्मगोचरे तद् विभोरात्मनो ज्ञानं समवायीति मात्रिता। अतः स्वान्तेन योगश्चेत् जातः क्वापि आत्मगोचरे क्वापि योगः स्वान्तेन यदि जातः मनः तद्विभोरात्मनो ज्ञानं समवायीति मात्रिता। तत् विभोः आत्मनः ज्ञानं समवायी अर्थात अन्योन्य समवेतं स्यात्। मात्रिता समवायी ज्ञानं समवायी इति मात्रिता समवायी स्यात्। जातेति सर्वदेहस्थं जीवनं किं न सिद्ध्यति येन यैव किं न किं युक्त्या घटादेर्जीवनं भवेत्। तो सर्वदेहस्थं जाता इति सर्वदेहस्थं जीवनं सर्वदेहस्थं एके सर्वत्र सर्वेषु देहेषु जीवनत्वं कथं न भवति। अनयैव न किं युक्त्या घटादेर्जीवनं भवेत्। घटादीनामपि जीवनम् अनया एव युक्त्या कथं न भवति। विभावात्मनि जातं हि ज्ञानं यत् अस्य समवायित्वे सति। विभोः यदि समवायी मातृता स्यात् आत्मनः ज्ञानं यदि समवायी स्यात् मातृत्वं तेन यत्र क्वापि मातृता स्यात् तत्र ज्ञप्तिमात्रत्वं तत्र ज्ञानात्मकत्वं स्यात्। देहमात्रे पुनः स्वान्ते भवेत् सा अवयवा विभावात्मनि जातं हि विभौ आत्मनि जातं हि ज्ञानं तत्रैकदेशतः देहमात्रे पुनः स्वान्ते भवेत् सा अवयवा स्थितिः। यदि विभोः एकदेशतः यदि ज्ञानं जातं तत्र देहमात्रे पुनः तस्य सावयवा स्थितिः पृथक् पृथक् कर्णेन्द्रिय इत्यादि संयोगेन तस्मिन् भेदा सावयवत्वं स्यात्। विभुत्वे मानसस्य स्यात्। विभुत्वे मानसस्य स्यात् युगपत् सर्ववेदनम्। यदि मनः विभुः अत्र मनसः अणुत्वं मीमांसितं निरसितम् इदानीं विभुत्वे सति युगपत् सर्ववेदनं एकस्मिन् एव क्षणे सम्पूर्णं तत्र ज्ञानं मनसि स्फुरेत्। नित्ये च मनसि ज्ञानं सर्वदैव भवेत्। अतैव मनसि यत् ज्ञानं भवति तत् सदैव भवेत् चिराय तज्ज्ञानं स्यात्। मोक्षावस्थापि विज्ञान योगिनी एव उपजायते मुक्तौ चात्मनो योगो नास्तीत्येतन् महाद्भुतम्। मोक्षावस्थापि विज्ञान योगिनी विज्ञानेन युक्ताः एव विज्ञान योगिनी एव उपजायते मोक्षावस्था।
मोक्षावस्थायां मुक्तौ चात्मनो योगो नास्ति इत्येतत् महद्भुतम्। यदि मुक्तः तत्र आत्मनः योगः नास्ति मनसा इति महद्भुतं। मुक्तौ च आत्मनो योगो नास्ति इत्येतत् महद्भुतम्। मोक्षावस्थापि विज्ञान योगिन्येवो मोक्षावस्थायामपि यदि विज्ञान योगिनी मोक्षावस्था भवति, मोक्षावस्था यदि न स्यात् विज्ञान योगिनी, तो तर्हि अहं मुक्तः इति प्रत्ययः न स्यात्। मुक्तो चात्मनो योगो नास्ति इत्येतत् महाद्भुतम्। किं हि व्यापकता मोक्षे स्वात्मनो विनिरुध्यते। अभौतिकं चेत सर्वार्थं कथंकारं मनो भवेत्। तो मोक्षे व्यापकत्वा स्वात्मनः न विरुध्यते। अभौतिकं चेत सर्वार्थं कथंकारं मनो भवेत्। यदि अभौतिकम् अर्थात भौतिकं यदि प्रपंचोत्तीर्णं यदि मनस्स्यात् सर्वार्थं कथंकारं मनो भवेत्, तद् मनः कथं स्यात्। विशिष्ट विषय व्यक्ति कौशलादेव चक्षुषः तेजसत्वम् अभीष्टं हि तन्मनो भौतिकं न किम्। सर्वार्थत्वेन मनसः किमन्यैरक्षरडम्बरैः ननुपाह्यैः अस्य विषये प्रागस्त्यक्षोपयोगिता। विशिष्ट विषय व्यक्ति कौशलात् चक्षुषः विशिष्ट विषय व्यक्ति कौशलादेव तेजसत्वम् अभीष्टं हि तन्मनो भौतिकं न किम्। तो मनसः अभौतिकत्वं यत्पुरा प्रोक्तं तत् मनसः भौतिकत्वं स्थाप्यते वादिभिः। सर्वार्थत्वे च मनसः किमन्यैरक्षडम्बरैः। यदि मनसः सर्वेषां सर्वविधं ज्ञानं मनसा स्वयमेव जायते, तर्हि अक्षडम्बरैः श्रोतृत्वचक्षु रसना ग्रहण इत्यादिना संयोगेन किं प्रयोजनम्। ननु बाह्यस्य विषये प्रागस्त्यक्षोपयोगिता। तो यदि बाह्य विषयेषु साक्षात् मनः न प्रयुज्यते, अक्ष इंद्रियाणां द्वारेणैव भवति इति चेत्, तथा हि इंद्रिय संदृष्टे पाश्चात्या मनसः स्थितिः अत्र उच्यते यथेव प्रागिन्द्रियेण न गृह्यते। तो तथा हि इंद्रिय संदृष्टे इंद्रियादिभ्यः यत् विषयाणां ग्रहणं भवति तस्य पश्चात् मनसः स्थितिर्भवति अत्र उच्यते यथेव प्रागिन्द्रियेण। बृहदारण्यके यस्य उदाहरणं वर्तते। अन्यमना भुवं सावधानपूर्वकं मया न श्रुतम् अहम् अन्यमना भुवम् इत्यादि बृहदारण्यके अस्य समाधानं वर्तते। तच्चेत् स्वलक्षणं पश्चाद् अनुयन्त्रिति का कथा। अथ सामान्यमात्रं तद्गृहीतं प्राक् तदिन्द्रियैः व्यक्तिनिष्ठं तदानीं च मनसा व्यक्तिनिष्ठयः नास्तीति मनसा अकस्मात् सामान्यग्रहणं भवेत्। विना व्यक्तिग्रहेणैव इति मनसा व्यक्तिनिष्ठयः व्यक्तिनिष्ठः भवति, व्यक्तिनिष्ठं नास्ति इति मनसा कस्मात् सामान्यग्रहणं कथं भवति। ग्रहं विना सामान्यग्रहणं न भवति। सामान्यग्रहणे च सर्वार्थत्वं निरुध्यते। विशेषग्रहबन्धस्य सर्वशब्दविलोपतः आशुगामित्वमेतस्य यच्चोक्तं तत्र वस्तुनि पुरः स्थिते स्वहस्तादौ किञ्चित् दूरगते घटे अतिदूरे च मेर्वादे कथं तुल्यैव गन्तृता। आशुसञ्चारिणां तस्मात् क्वापि पूर्वकतेजसा सविधत्वेन विशेष प्रविभाव्यते। कथंचा भौतिकं सूक्ष्मं गृह्णीयात् पर्वतादिकम् अभिव्यक्तिः समानस्य समानेव विधीयते। ननु वस्तु प्रकृति बुद्धि एतावता व्यक्तिग्रहणं विना सामान्यं न भवति। विशेषग्रहबन्धस्य सर्वशब्दविलोपतः आशगामित्वम् इत्येतस्य यच्चोक्तं वस्तुनि पुरस्थिते स्वहस्तादौ दूरघटे गते अतिदूरे मेर्वादौ तत्र तुल्यैव मनसः गन्त्रता भवति। आशुसञ्चारिणां तस्मात् क्वापि पूर्वकतेजसां सविधत्वेपि विशेषप्रविभाव्यते। यत् क्वापि पूर्वकतेजसां मनसा गति क्व भवति तत्पूर्वम् आशुसञ्चारिणां मनप्रवृत्तीनां सविधा असविधत्वेन विशेषप्रविभाव्यते। कथंचा भौतिकं सूक्ष्मं गृह्णीयात् पर्वतादिकं
तो अभौतिकं यदि मनः अभौतिकं मनसः भौतिकत्वं नास्ति इति यत् पुरा प्रोक्तं वादिना प्रतिज्ञातं, तो पर्वतादिकं कथं गृह्णीयात्? अभिव्यक्तिः समानस्य समानेन विधीयते। अत्र समानस्य एव यदि भौतिकस्य अभिव्यक्तिः भवति, अभौतिकेन अभौतिकस्य अभिव्यक्तिः भवति, अभौतिकं यदि मनः अभौतिकं तर्हि अभौतिकं सूक्ष्मं, तो पर्वतादिकं स्थूलं कथं गृह्णीयात्? ननु वस्तु प्रकृति बुद्धिस्ततोऽहङ्कृतो मनः इत्थम् अपि अणुता नैव मनसः सम्प्रसिद्ध्यति। तो प्राकृति स्यात् बुद्धिः तथा अहंकारः तथा मनः इत्थम् अपि मनसः अणुता न सम्प्रसिद्ध्यति। मनः अणुः वा विभुः वा इत्यत्र शास्त्रार्थः विचारः चलति। व्यापकत्वेन पूर्वोक्तदूषणानि निस्थितानि अलम् इत्थं न मनोयुक्त्यंशैर् मानसौ अर्जनायनः यादृग वाद्यन्तरैः इष्टं द्वैतव्यामूढदृष्टिभिः चिदात्मनः प्रकाशस्य तथा भागिनी या शक्तिस्तन्मनस्त्वस्तु स्वातन्त्र्योपकल्पितं यत्र श्रोतं नभस्तत्र सर्वशब्दश्रुतिर्भवेत् चक्षुराध्यश्च सर्वत्र निर्विविध्यं यतो नभः। तो व्यापक पूर्वोक्त दूषणानि ननु वस्तु प्राकृति बुद्धि प्राकृति बुद्धि अहंकारः ये मनो प्रकृतेरनन्तरं बुद्धिः अहंकारः मनः इत्थमपि अणुता नैव मनसः सम्प्रसिद्ध्यति। एवं यदि प्रकृति बुद्धि अहंकार मनतिक्रमेण यदि अस्य मनस्तत्वं स्यात् चेत् तर्हि अपि मनसः अणुता न प्रसिद्ध्यति। व्यापकत्वेन पूर्वोक्तदूषणानि सिद्धान्यलं। व्यापकत्वे सति पूर्वोक्तदूषणानि यथा अभौतिकेन मनसा भौतिकं पर्वतादीनां ग्रहणं कथं भवति इत्यत्र विसङ्गतिः समायाति। इत्थं मनो न युक्त्यंशैर्मानसाव अर्जनायनः यादृग वाद्यन्तरैरिष्टं द्वैतव्यामूढदृष्टिभिः चिदात्मनः प्रकाशस्य यथा भासन भागिनी या शक्तिस्तन्मनस्त्वस्तु स्वस्वातन्त्र्योपकल्पितं। तो मनः द्वैतिभिः व्यामूढदृष्टिभिः यादृशः मनः कल्पितं प्रतिपादितं मनस्तत्वं तादृशम् अस्माभिः न परिकल्प्यते, किन्तु चिदात्मनः प्रकाशस्य तथा भासनभागिनी या शक्ति या चिदात्मनः प्रकाशस्य तथा आभासस्य भागिनी या शक्तिर्भवति तन्मनस्तत्त्वः तन्मनस्तु अस्तु स्वस्वातन्त्र्योपकल्पितं। तन्मनः स्वस्वातन्त्र्येण उपकल्पितं मनः भवति। यत्र श्रोत्रं नभस्तत्र सर्वशब्दश्रुतिर्भवेत् चक्षुराद्यैश्च सर्वत्र निर्विबन्धं यतो नभः धर्माधर्वैर्विबन्धश्च युक्त्युपन्यास कैवली बाधिर्यादि कथं च स्यात् कथं वा तच्चिकित्सनं बन्धाश्रय विघातेन तदनुग्रहतस्तथा अक्षं स्वावयवेष्वेव अग्रे त्रुटितं वर्तते। समवायिनः विशेषेण नभो नैव क्वाप्याश्रितम् इति स्थितिः संयोगिता तु अग्रेपि त्रुटितं साकं भावेन वर्तते। तदनुग्रहघाताभ्याम् अपि विक्रियतां। ततः यदनुग्रह तस्यानुग्रह स तदाश्रयः इतीयं स्ववचः कृप्तिर्सारैव विभातिनः आश्रयद्वारकोक्षाणाम् अनुग्रह इति स्फुटम्। अत्र यत् अनुग्रहः शिवार्कमणिदीपिकाकारेण यादृशं व्याख्यातं तदत्र नास्ति। अत्र यद अनुग्रहतः तस्यानुग्रह स तदाश्रयः। यद अनुग्रहतः तस्या अनुग्रह तदाश्रयः। यद अनुग्रहतः तस्य अनुग्रह भवति स तदाश्रयः इतीयं स्ववचः कृप्तिः सारैव विभाति नः। तो इति तदनुग्रह घाताभ्याम् अपि विक्रियताम्
ततः यदनुग्रहतः तस्यानुग्रहः स यदाश्रयः यदनुग्रहतः तस्या अनुग्रहतः तस्य अनुग्रहः स तदाश्रयः यस्य अनुग्रहात् तस्य अनुग्रहः भवति स अनुग्रहकृत्यस्य आश्रयः इत्येव ये कथयति माहेश्वराभिनवगुप्तः यदस्माकं स्ववचः कृप्तिः इतीयं स्ववचः कृप्तिर्निस्सारैव विभातिनः आश्रयद्वारकोक्षाणाम् अनुग्रह इति स्फुटम् अविधत्स्व क एतेषाम् आश्रयेषु इति चोदिते यदनुग्रह योगोस्य स एव आश्रय इत्ययं न्यायो अन्योन्यसमालम्बी न चक्रकं नाति वर्तते। अत्रापि चक्रापत्तिन्यायः अन्योन्यसमाश्रयः चक्रापत्तिन्यायः अत्र भवति। आश्रय अनुग्रहकृत्यस्य कः आश्रयः ये अत्र शंका उदयति। तदनुग्रहघाताभ्याम् अपि विक्रियतां ततः यदनुग्रहतः तस्यानुग्रहः यस्य अनुग्रहवशात् यस्य अनुग्रहः भवति स तदाश्रयः तस्य अनुग्रहस्य आश्रयः अर्थात अनुग्रहीता अनुग्रहकारकः परमेश्वर एव आश्रयः न यस्य अनुग्रह तस्य अनुग्रह स आश्रयः स तदाश्रयः अनुग्रहीतः अनुग्रहस्य आश्रयः इतीयं स्ववचः कृत्ति निस्सारैव विभातिनः ये स्ववचः वचांसि अत्र निस्सारः प्रतीयते। आश्रयद्वारकोक्षाणाम् अक्षाणाम् अनुग्रह इति स्फुटम् अभिधत्स्व क एतेषाम् आश्रयो अस्तु इति चोदिते आश्रयस्य द्वारः कः अक्षाणाम् अनुग्रहः अक्षाणाम् अनुग्रहस्य द्वारः करणेन्द्रियाणि आश्रयः तो एतेषाम् आश्रयः कः करणेन्द्रियाणाम् आश्रयः कः इति पृष्टे सति यदनुग्रह योगोस्य अस्य स एव आश्रयः अस्य यः अनुग्रहयोगः अनुग्रहयोग्यः इति समीचीनं स एव आश्रयः इत्ययं न्यायो इत्याशं न्यायो अन्योन्यसमालम्बी चक्रकं नाति वर्तते। अन्योन्याश्रयत्वदोषः अत्र न आयाति। वायोर्वेगवती तावद् अनिरुद्धा स्थितिः स्थिता देहशेषे ततस्पर्शः न कुड्यः इति कः क्रमः। यत् चक्रापत्तिः अन्योन्याश्रयदोषः तर्हि एव न आयाति। वायुप्रकृति यथोक्तं वायुः स्पर्शगुणः वायुः यस्य शिवार्कमणिदीपिकाकारेण तिरोभावकृतस्य आश्रयः अनुग्रह कृतस्यपि आश्रयः अग्रे मीमांस्यते तत् अस्मिन् अधिकम् अस्मिन् बहु पाण्डित्यं वर्तते। अत्र केवलं उल्लेखमात्रम् एव। वायुः प्रकृति यच्चोक्तं स्पर्शनं तद्विविच्यते। वायोर्वेगवती तावत् अनिरुद्धा स्थितिः स्थिता। वायुः प्रकृतिः स्पर्शं वायुः वेगवान् वायुः तावद् यदि वायुः स्थिरः तो तस्य स्थितिः देहदेहे ततस्पर्शः न कुड्य इति क्रमः। चक्षुष तद्वत् चक्षुषामपि तेजसं तेजः प्रसृतं बाह्यगोचरे चक्षुषः तेजः प्रसृतम् अर्थान् रूपप्रधानांश्च वेत्ति इत्येतन् निरूप्यते। अदृश्यं यदि तेजः प्रेर्यते मनसा कथं प्रेरणं नय्य विज्ञानं कदाचित् उपपद्यते इन्द्रियेण न च ज्ञातं कदाचित् चाक्षुषं महा न चापि इन्द्रियविज्ञाते स्वतन्त्रं भवतां मनः अप्रेरितं च तत्पश्येत् सर्वतः सर्वथा सदा असामञ्जस्यमेव स्यात् प्रवृत्तौ वा निवर्तने किंच गोकलसंस्थानं तावत् च यदि तन्मः तावतः तद्गतस्यैव ग्रहः स्यात् नान्यथा क्वचित् तथैतद् विपरीतं तु गोलकेऽपि निमीलने। विपरीतक्रमे इदानीं संहारक्रमे गोलकस्य निमीलने अपि तद्वदेव प्रवृत्ति और निवृत्ति यदि प्रेरितं मनसः प्रेर्यत्वं स्यात्
स्वतंत्रं भवतां मनः यदि मनसः यदि प्रेर्यत्वं स्यात् अप्रेरितम् अपि सर्वतः पश्येत् और गोलक प्रवृत्तौ निवृत्तौ विषयात् प्रवृत्तौ प्रवर्तने निवर्तने च यदि न प्रेरकत्वं न स्यात् तर्हि तत्र असमञ्जसः स्यात् इति एतावता प्रतिपादितम्। उन्मीलिते च सर्वत्र वस्तुनि ग्रहणं भवेत् उन्मीलिते चक्षुषी च प्रसृते रश्मिमण्डले तस्यास्ति न पटस्येव संवृतिर्नैव नेत्रमीलने ततो निमीलितम् अक्षस्य वस्तुदृष्टिर्न किं भवेत्। उन्मीलने सति सर्वत्र वस्तुनि ग्रहणं भवेत् यदि प्रेरकत्वं मनसः प्रेरकत्वं नास्ति। उन्मीलिते च प्रसृते रश्मिमण्डले तस्यास्ति न पटस्येव संवृतिर्नैव मीलने ततो निमीलिताक्षस्य वस्तुदृष्टिर्न किं भवेत्। घने चातपमध्येऽस्ति विनिमीलितचक्षुषः चित्रतेजो अवभानं तत्पीडिताक्ष युगस्य च योगिनां बिन्दुरध्वान्ते बिन्दुदृग्ध्वान्ते कथं तद्वा भविष्यति भवेद् उन्मीलितेऽप्यक्षणि न वस्तुग्रहणं क्वचित्। घने चातपमध्येऽस्ति विनिमीलितचक्षुषः चित्रतेजो अवतानां तत्पीडिताक्षयुगस्य च यथा योगिनां बिन्दुदृग्ध्वान्ते योगिनः बिन्दुचक्रे बिन्दु इत्यस्मिन् संयमं कुर्वन्ति तो बिन्दुदृग्ध्वान्ते बिन्दोः अनन्तरं ध्वान्तं तत्र अन्धकारः भवति तत्र कथं तद्वा भविष्यति भवेद् उन्मीलितेऽप्यक्षिणि न वस्तुग्रहणं क्वचित्। घने तातपमध्येऽस्ति विनिमीलितचक्षुषः तेजोवभावनं तत्पीडितचक्षुयुगस्य च निमीलिताक्षस्य वस्तुदृष्टिर्न किं भवेत्। घने च आतपमध्येऽस्ति विनिमीलितचक्षुषः यः घने यदि आतपः घनेन सूर्यं आतपः मेघैराच्छन्नं तत्र चक्षुंसि यस्य मीलितानि सन्ति तस्य चित्रतेजो अवभानं तत्पीडितचक्षु अक्षयुगस्य चित्रतेजस्य अवतानं यथा भवति तद्वत् बिन्दुदृग्ध्वान्ते योगिनाम् अपि तत् कथं भविष्यति कथं तद्वा भविष्यति भवेद् उन्मीलितेऽपेक्षणि ये योगिनां बिन्दुदृग्ध्वान्ते अत्र काचित् प्रक्रिया वर्तते यत् तस्मिन् आसीत् अदृष्टमण्डलोऽप्येवं परात्रिशिकायाम् आसीत्। अदृष्टमण्डलः भवति यो कनीनिक नेत्र योगिनः नेत्रं निमील्य तत्र सूर्य चंद्र और वह्निमण्डलं पश्यन्ति तस्य अभ्यन्तरे बिन्दुर्भवति तस्य बिन्दोरन्ते तत्र अंधकारः प्रतीयते तो भवेद् उन्मीलितेऽप्यक्षणि न वस्तुग्रहणं क्वचित् मनोधिष्ठानयोगेन परमाण्वधिकप्रधा दीपापेक्षा च या मुष्य सापि किं न विपाद्यते। दीपप्रकाशः स्वान्तात्म नेत्रार्थेषु उपकारकः न प्रत्येकं मनोवृत्ते संस्कारस्तेन चोद्भवेत्। दीपापेक्षा मनसः अधिष्ठानयोगेन परमाण्वधिकप्रधा परमाणोः यदि अधिकप्रधा दीपापेक्षा च या मुष्य सापि किं न विबाध्यते। दीपस्य अपेक्षा परमाणोः अधिकं यत् भवति तस्य मनसः अधिष्ठानयोगेन तस्य दीपस्य अपि अपेक्षा न भवति। दीपप्रकाशः स्वान्तात्म नेत्रार्थेषु उपकारकः स्वान्त आत्मनेत्रेषु उपकारकः दीपप्रकाशः न प्रत्येकं मनोवृत्ते संस्कारस्तेन चेत् भवेत्। दीपे संकल्प्यमाने स्याद् रात्रौ रूपपरिग्रह दीपस्य संकल्पमात्रेणैव रात्रौ रूपग्रहणं भवेत्। आत्मनः संस्क्रिया चेत् स्यात् तस्य सर्वगतत्वतः सर्वदा आत्मनः संस्क्रिया चेत् स्यात् तस्य सर्वगतत्वतः आत्मनः सर्वगतत्वात् आत्मनः यदि संस्कारः स्यात् सर्वदा रूपसंवित् स्यात् संयोगः संस्क्रियायतः।
तस्य आत्मनः रूपसंयोगः स्यात्। संयोगः संस्क्रिया नाम संयोगः एव भवति एतेषां मते। अमूर्तस्यापि नित्यस्य पुण्यसंस्कारः उच्यते। अमूर्तस्य नित्यस्य अन्य कोऽपि संस्कारः न भवति, केवलं रूपसंवित् इत्यस्य संयोग एव संस्क्रिया भवति। नेत्रोपकारकश्चेत् तर्हि नेत्रदेशस्थितेर्चिषि तेजो मध्यगतं रूपं न भासेत कदाचन। यदि दीपादीनां नेत्रोपकारकत्वं स्यात् चेत् तर्हि नेत्रदेशस्थिते अर्चिषि नेत्रगोलके निपीड्य तस्मिन् ज्योतिः प्रतीयते। आगमिकाः ये आगमशास्त्रे दीक्षिताः तस्य मण्डलम् इति नामधेयः भवति। मण्डलं गुरूणां मण्डलं प्रदर्श्यते। तो तेजो मध्यगतं रूपं कदाचित् तस्य भासं तस्य भासः भानं न स्यात्। यदि नेत्रोपकारके दीपे तस्य अभावे नेत्रगत यत् तेजः भवति तस्मिन् मध्ये रूपस्य भानं न स्यात्। ननु तद् वेद्यदेशेऽसौ नायनः किरणव्रजः अन्त तत्रैव विज्ञानम् आत्मदेशे न किं भवेत्। यदि तद् वेद्यदेशे ये नायनः किरणव्रजः नायन नेत्ररश्मीनां यत् तत्र ज्योतीनां तत्र वेद्यदेशे येषां तत्र गमनं भवति नेत्ररश्मीनां, तो तत्रैव विज्ञानम् आत्मदेशे आत्मदेशेन किं भवेत्। तद्वत् आत्मदेशे विज्ञानं ये नायन किरणानां गतिपूर्वकं कथं न भवति। तथैव आत्मा विभुत्वेन तत्रैव करणं यतः तस्मात् भोगाश्रयो देहो जीवन्निति पृथोक्तयः। तत्रैव आत्मा विभुत्वेन तत्रैव करणं यतः तस्मात् भोगाश्रयो देहो जीवन्निति पृथोक्तयः। नायनानां मयूखानां गन्तृत्वे वसिते सति अनावृतेरण्यमार्गे स्वहस्तात् प्रभृतिस्फुटम् अर्घचन्द्रादिसन्दृष्टिः कथं नामोपजायतां शीघ्रत्वेपि यतः प्रोक्तभेदो दूराविदूरगः दीपनेत्रावभासाभ्यां छन्ने तस्मिन् कथं मतिः शुद्ध एव भवेद् भावे ताभ्यां व्यामलताजुषि अंधत्वं तच्चिकित्सा च न युक्त्याश्रयदूषण रसना च जलात्मा चेत् जलं श्रुति मद्यतः ततस्थैर्यं कथं तस्य काचनाना रसप्रधा तस्यैकाग्रता संयोगे तस्याः नैकरसस्थितेः। दीप नेत्र अवभासाभ्यां छन्ने तस्मिन् कथं मतिर्भविष्यति। ये तत्वत आत्मा ये भोगाश्रयो आत्मा विभुत्वेन तत्रैव कर्महन्त तत्रैव विज्ञानम् आत्मदेशे किरणानां गतिः कथं न भवति। तत्रैव आत्मा विभुत्वेन तत्रैव करणं यतः तस्मात् भोगाश्रयो देहो जीवन्निति वृथोक्तयः। नायनानां मयूखानां गन्तृत्वे अवसिते सति अनावृतेरण्यमार्गे स्वहस्ता प्रवृत्तिः स्फुटम्। इता नायनानां मयूखानां नेत्रात् हस्तं हस्तात् क्वचित् अरण्यम् अरण्यात् दूरं पर्वतम् इत्यादिषु या गतिर्भवति नेत्ररश्मीनां तत्र अर्कचन्द्रादिसन्दृष्टिः कथं नामोपजायतां शीघ्रत्वेपि यतः प्रोक्त भेदो दूरा विरोधः। तो अर्कचन्द्रादिसन्दृष्टिः कथं भविष्यति। दीपनेत्रावभासाभ्यां छन्ने तस्मिन् कथं मति शुद्ध एव भवेद्भावे ताभ्यां व्यामलताजुषि अंधत्वं तच्चिकित्सा न ये अस्य श्वः विचारः भविष्यति। जी अच्छा नारायण प्रणम्यन्ते सन्ति। No learn.